कर्पूर नीराजनं दर्शयामि श्रीनाथनायकस्य श्री भूनीला समेत श्री श्रीनिवास स्वामिनः प्रीत्यर्थं श्री श्रीनिवास स्वामिनः लीला कल्याण महोत्सवाख्यंच कर्मणि कदंग भूत क्रियमान सकल कर्मसु न्यून अतिरिक्त दोष निवृत्ति द्वारा एतत् कल्याण सुसाफल्यता सिद्ध्यर्थं भक्तजन परिपूर्ण भगवद अनुग्रहेण भक्तजनानां दिनदिनाभिवृद्ध्यर्थं चतुर्विध पुरुषार्थ सिद्ध्यर्थं सर्वेषां भक्तजनानां भगवद अनुग्रहेण उन्नतोन्नत ऐश्वर्याभिवृद्ध्यर्थं एतत् विशेष वैवाहिक महोत्सव कर्मणि सद्भिर्महाजनैः सह सुपुण्याहं करोमि स्वस्ति सुप्रोक्षितं प्रजापतिः प्रियता ओम शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः ओम शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे इदं विष्णुर्विचक्रमे त्रिधानदधे पदम् त्रीणि पदानि चक्रमे विष्णुर्गोपा अदाभ्यः कर्माणि पश्यदेतो अव्रतानि पस्पसे तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरजः तद्विप्रासो विपन्यबोधाग्रवाकं सस्समिद्धति सन्वासिष्यामि जुधा प्रजामायुर्धनच्छा वो हव्यामृतस्वजीनाकुं सुजिकं हिनाम्यद्धरकुं सुजिभ्यः ओम द्रविनोदाद्रविणसस्तुरस्य द्रविनोदास्सनरस्य प्रियं सदा सविता पश्चातात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् नमो नमो भवति जायमानोऽह्नः आप्खेतुर्षसामेत्यग्रे विद्युन्नयापतन्तीत विद्योद्भरन्ति मे अप्याकाम्यानि एव शरदो वर्धमानः शतं हे एमन्तात् शतमवसन्तात् अष्टौ देवावसवः सोम्यासश्चरस्रो देवीरतनाश्रमिष्ठाः हिरण्यरूपस्य हिरण्यसन्दृगपान्नपात्सेतु हिरण्यवर्णः